अथैकादशोऽध्यायः श्रीशुकवच त एवं शंसतो धर्मं वच पत्युरचेतसः नैवागृह्णन्भयत्रस्ताः पलायनपरान्नृपविशीर्यमाणाम् पृतनाम् आसुरेमसुरर्षभः कालानुकूलैस्त्रिदशैः काल्यमानामनातवत् दृष्ट्वा तप्यथ सङ्क्रुद्ध इन्द्रशत्रुरमर्षितः तान्निवार्यो जस राजन् मुवाचः किम्बवुच्चरितैर्मातोर्दावद्भिः पृष्ठतो हतैः न हि भीतवदश्लाघ्यो न स्वर्ग्यशोरमाणिना यदि वप्रधने श्रद्धा सारम्भा हृदि अग्रे तिष्ठतमात्रम् मे न चेद् ग्राम्यः सुखे स्पृहा एवं सुरगणान् क्रुद्धो भेषयन्वपुषा रिपोन् व्यनदत्तमहाप्राणो येन लोका विचेतसः तेन देवगणा सर्वे वृत्रविस्फोटनेन वै निपेतुर्मूर्छिता भूमौ यतैवा ममर्दपद्भ्यां सुरसैन्यमातुरं निमीलिताक्षं रणरङ्गदुर्मदः गां कम्पयन्नुद्यतशोलवोजसा नालम्बनम् यूतपत्तिर्यथोन्मदः विलोक्य तं वज्रधरोत्यमर्षितः स्वशस्त्रवेभिद्रवते मा गदाम् चिक्षे पतामापतते सुधुःसहम् निश्चिक्षे पतामा पतते जग्राहवामेन करेण लीलया सय्येन्द्रशत्रुकुपितो भृशन्तया महेन्द्रभाहं गदयोऽग्रविक्रमः जगाणकुम्भस्तलवुन्नदन्मृधे तत्कर्म सर्वे समपूजयन् नृप ऐरावतो वृत्र वृत्रगदाभिमृष्टो विघोर्णितो धृक्कुलिशाहतो यथा अपासरद्भिन्नमुकः सहेन्द्रो मुञ्चन्नसृक्सप्त धनुर्भृशार्तः नः सन्नवाहाय विशन्नचेतसे प्रायुङ्क्तभूयस गदामात्मा इन्द्रो मृतस्यन्देकराभिमर्श कराभिमर्श वेतव्यतक्षतवाहो सतं नृपेन्द्राहवकाम्यया रिपुं वज्रायुधं भ्रात्रो हणं विलोक्य मरंश्च तत्कर्म नृशं स मंहः शोकेन मोहेन असञ्जगाद वृत्रवाच दृष्ट्या भवान्मे समवस्थितो रिपुर्यो ब्रह्महा गुरुहा भ्रातृहाच दिष्ट्यानृणोद्याहमसत्तमत्वया मच्चोलनिर्भिन्नदृशदृधाचिरात् योनोऽग्रजस्यात्मविदो द्विजातेर्गुरोरपापस्य च दीक्षितस्य विश्रव्यगेन शिरांस्य वृच्छत् पशोरिवाक् करुणस्वगर् पशोरिवाकरुणः स्वर्गकामः ह्रीश्रीदयाकीर्तेभिरुञ्झितम् त्वाम् स्वकर्मणा पुरुषादैश्च गर्ह्यम् कृच्छ्रेणमुूलविभिन्नदेहम् अस्पृष्टवह्निं समदन्ति गृध्राः अन्ये नु ये त्वेह नृशं समज्ञा ये ह्युद्यतास्त्राः प्रहरन्ति मह्यम् तैर्भूतनाथान्सगणान्निशातत् त्रिशूलनिर्भिन्नगलैर्यजामि अतो हरे मे कुलिशेन वीर हर्ता प्रमत्यैव शिरो यदीह तत्राणृणो भूतबलिम् विधाय मनस्विनां पाधरजप्रपस्ये सुरेश कस्मान्न हिनोषि वज्रं िते वैरिणी मय्यमोघम् मा संशयिष्ठानगदेववज्रं स्यान्निष्फलं कृपणार्ते व्यान्वेषवज्रस्तवशक्रतेजसा हरेर्दधी चेस्तपसा च तेजितः तेनैव शत्रुं जहि विष्णुयन्त्रितो यतो हरिर्विजय श्रीर्गुणास्ततः अहं समाधाय मनो यथाः सङ्कर्षणस्तच्छरणारविन्दे त्वद्वज्ररं हो लुले तग्राम्यपाशो गतिं याम्य याम्यपभिद्धलोकः पुंसां किलैकान्तधियां स्वकानां या सम्पदोधिभिः भूमो रसायां नर्रातियद्वेष उद्वेग आधिर्मदक्कलेर्व्यसनं सम्प्रयासः त्रैर्वर्गिकाया स विघातमस्मत्पतिर्विधत्ते पुरुषस्य शक्र ततो नुमे यो भगवत्प्रसादो यो दुर्लभो किञ्चन गोचरोण्यैः अहं हरे तव दासानुदासो भवितास्मि भूयः मनस्मरेता सुपतेर्गुणांस्ते गृणीतवाक्कर्म करोतु कायः नन्नाकपृष्टम् न च पारमेष्ट्यम् नः सार्वमौ नः सार्वभौमम् न रसाधिपत्यम् वा समञ्जसस्त्वाभिरहय्यकाङ्क्षे अजातपक्षा इव मातरं खगाः स्तन्यं यतावत्स यथावत्सतराक्षुधार्थाः प्रियं प्रिये व्युषितं विशन्ना मनोरविन्दक्षदिदृक्षते त्वां मम श्लोकजनेषु सख्यं संसारचक्रे भ्रमतः स्वकर्मभिः त्वन्माययात्मात्मजदारगेहेश्वासक्तचित्तस्य न नाथ भूयात् इति श्रीमद्भागवते महापुराणे स्यां संहितायां षष्ठस्कन्धे वृत्रस्येन्द्रोपदेशो नामैकादशोऽध्यायः